नमो नमः। अजयं भारतम् इति संस्कृतवार्तावाहिन्यां समेषां स्वागतम्। अद्य सौदी किङ्ग्स् अण्ड् देर् प्रापर्टी सेल्लिङ्ग् स्प्री इत्यस्मिन् अंशे चर्चा भविष्यति। अर्थात् सौदीराज्ञां सम्पत्तिविक्रयणसरणिः इति विषयः। सौदी अरेबिया इति देशविशेषः। भूमण्डले कुत्र वर्तते अयं देशः इति आदौ पश्यामः। मिडल् ईस्ट् एशिया, मध्यपूर्व आसिया खण्डे अत्र मध्यभागे वर्तते। अस्य प्रतिवेशी देशाः के इति पश्यामश्चेत् उत्तरस्यां दिशि इराक्, सिरिया, जोर्डन्, इस्रायेल् वर्तन्ते। दक्षिणे ओमान्, यमन्, पूर्वभागे कुवैट्, पश्चिमभागे तावत् रेड् सी इत्युच्यमानः समुद्रश्च वर्तते। अस्य देशस्य मूलाधारः तैलोत्पत्तिः। प्रपञ्चे सर्वेभ्यो देशेभ्यो तैलस्य आपूर्तिः एतस्मात् देशादेव भवति इति कारणेन अयं देशः धनाढ्यदेशेषु गण्यते। यतोहि तैलस्य आवश्यकता सर्वेभ्यो भवति। अत एव तैलस्य विक्रयणेन निर्यातेन अयं देशः आर्थिकीं वृद्धिं लभते। अत्र सम्पत्तिविक्रयणसरणिः यदुक्तं पूर्वं राज्ञां, सौदीराष्ट्रस्य अयं विशेषः यत् अत्र राज्ञां परिपालनं चलति। अर्थात् राजपरिवारीय सदस्याः एव सर्वत्र अधिकारे तिष्ठन्ति। मन्त्रिणः, सचिवः, दूताः एते सर्वे राजसदस्याः, राजपरिवारस्य सदस्याः एव भवन्ति इति अत्र अवधेयम्। उदाहरणरूपेण प्रिन्स् बन्दर् बिन् सुल्तान् अल् सौद् इति यदुक्तं सौदी राजसम्बन्धीकः इत्यस्मिन् अर्थे भवति। अयं बन्दर् बिन् सुल्तान् अस्य सम्पत्तिः इङ्ग्लेण्ड् देशे एस्टेट् वर्तते, कश्चन प्रासादः इति मन्यताम्। सः विक्रीतः जातः। 120 मिलियन् पौण्ड् धनं प्राप्तम् अनेन। एवञ्च अस्यैव आस्पेन् प्रापर्टीस् इति काचित् अन्या सम्पत्तिः, तस्यापि विक्रयणम् अनेन कृतमिति। $5.87 मिलियन् परिमितं धनम् अनेन प्राप्तम्। इतोप्यग्रे प्रिन्स् खालिद् बिन् सुल्तान् अल् सौद्, अयमपि राजपरिवारसम्बद्धः सदस्यः। अस्य बृहती विहारनौका एका 220 फीट् याट्, अस्यापि विक्रयणं जातं सद्यैव। $5.87 मिलियन् परिमितं धनमनेन प्राप्तम्। एवञ्च फ्रान्स् देशे प्यारिस् नगर ऐफिल् टवर् समीपस्थप्रासादः अस्यैव, तस्यापि विक्रयणं जातं। मोरोक्को राजा एनं प्रासादं क्रीतवान् इति। एवञ्च प्रिन्स् टोर्की बिन् अल् सौद् इति अन्यः कश्चन सदस्यः। अस्यापि USA मध्ये बेवर्ली हिल्स् म्यान्शन् इति प्रासादः आसीत्। प्रासादवत् बृहद्गृहम् इति मन्यतां, तस्यापि विक्रयणं जातम्। एवञ्च अस्यापि 203 फीट् याट् विहारनौका एका विक्रीता जाता। एवम् एतादृशविक्रयणस्य न केवलं सम्पत्तिः, तत्र अमूल्यानि रत्नानि वा भवन्तु, तेषाम् आर्ट् वर्क्, पेण्टिङ्ग्स् इति यदुच्यते, चित्राणि, तानि सर्वाणि अपि विक्रीयन्ते एते सदस्याः अधुना इति श्रूयते। अस्य मूलं कारणं वस्तुतः
एतेषां समेषाम् एतावत्पर्यन्तं यद् विक्रीतम् अनेन सङ्गृहीतं धनं पश्यामश्चेत् $600 मिलियन् परिमितं धनम् अनेन परिवारेण प्राप्तम् इति श्रूयते। अस्य मूलं कारणं किं? सर्वे एवं स्वसम्पत्तिं किमर्थं विक्रयणं कुर्वन्तः सन्ति इति पश्यामश्चेत् अस्य मूलं कारणम् अयमेव। अयं मोहम्मद् बिन् सुल्तान् इति अस्य नाम। अयम् अधुना सौदी अरेबिया देशस्य राष्ट्राध्यक्षः। अस्य वयः अत्यल्पमेव 36 वर्षाणि। अधिकारे अस्य अनुभवः कः इति पश्यामश्चेत् अयं रियाद् इति नगरस्य राज्यपालः आसीत्। हि वास् द गवर्नर् आफ् रियाद् प्रोविन्स्। एवञ्च रियाद् काम्पिटेटिव् कौन्सिल् इत्यस्य प्रधानसचिवः। हि वास् द चीफ् सेक्रेटरी जनरल् आफ् रियाद् काम्पिटेटिव् कौन्सिल्। कदाचित् अयं न्यायाध्यक्षः, न्यायाधीशः, चीफ् आफ् कोर्ट् अपि आसीत्। अग्रे रक्षणविभागस्य मन्त्री अपि सञ्जातोऽयं। हि वास् द मिनिस्टर् आफ् डिफेन्स् फॉर सौदी अरेबिया एट् सम् पॉइंट। अधुना अयं 17-तमे वर्षे पट्टाभिषिक्तः इति वक्तव्यं, क्रौन् प्रिन्स् अभूत्। अस्य लक्ष्यं किं साधयितुम् इच्छति, कुत्र सौदी अरेबिया देशं गमयितुम् इच्छति अयम् इति पश्यामश्चेत् अधुना तैलस्य अभियाचना विविधदेशेभ्यो अधिका वर्तते इति कृत्वा धनसम्पादनम् अस्य देशस्य सुलभः, किन्तु अचिरादेव एषा स्थितिः परिवर्तिता स्यात्। यतोहि प्रपञ्चे सर्वत्र तैलप्रयोगेण प्रदूषणं भवति, एवञ्च तैलप्रयोगेण धनव्ययोपि अधिकं भवति इति सर्वे देशाः अधुना वैद्युतीकरणे अर्थात् इलेक्ट्रिफिकेशन् आफ् कार्स्, ट्रेन्स्, विमानयानेपि तैलस्य आवश्यकता भवति। तत्र सर्वत्र यत्र यत्र तैलस्य प्रयोगो भवति तत्र सर्वत्र वैद्युतीकरणं क्रियते। तर्हि प्रदूषणस्यापि प्रभावः स्यात्, अधिकः न स्यात्, अर्थात् प्रदूषणम् अधिकं न स्यात्, एवञ्च धनव्ययोपि अधिकः मा भूत् इति धिया तस्यां दिशि अन्वेषकाः, गवेषकाः प्रयोगः कुर्वन्तः सन्ति। अतः अचिरादेव तैलस्य अभियाचना, डिमाण्ड् फार् आयिल् यदधुना वर्तते तादृशी स्थितिः अग्रिमदशाब्दे वा शताब्दे वा न स्यात्। तदानीं किं कुर्यात् अयं देशः? अस्य मूलसम्पादन उपायस्तु तैलविक्रयणमेव। अत एव तत्सर्वं परिवर्तयितुम् अधुना अस्मिन् देशे महम्मदीयाः निवसन्ति। तत्र अनेके नियमाः सन्ति। यदि तेषां नियमानाम् अनुवर्तने अग्रे कदाचित् वैश्वीकरणप्रक्रियायाम् अयं देशः भागो मा भूत्, तादृशी स्थितिर्वर्तते अधुना। तत् परिवर्तयितुं यतते अयं मोहम्मद् बिन् सल्मान्। अत्र कारणानि कानि इति पश्यामश्चेत् विश्वस्तरे तैलस्य अभियाचनाभावः, यथा पूर्वम् उक्तं, भ्रष्टाचारस्य नाशः। अस्मिन् देशे अधिकारस्तरे भ्रष्टाचारः, उत्कोचस्य परम्परा समधिका वर्तते। तद् नाशयितुम् इच्छति अयं। देशस्य आर्थिकाभिवृद्धिः अग्रेपि अग्रिमदशाब्दे ततः परं वा स्थिरतया वर्धेत इति आशा वर्तते अस्य। वैश्वीकरणप्रक्रियायां राष्ट्रस्य भागधेयो भूत् अग्रिमशताब्दे दशाब्दे वा। अन्यत् लक्ष्यं तु देशाभिवृद्धौ महिलानां योगदानम्। अधुना
सौदी अरेबिया मध्ये महिलेभ्यो विशेषतः प्रतिबन्धनानि समधिकानि। ताः किं वस्त्रधारणं कुर्युः इत्यारभ्य कुत्र गच्छेयुः, केन सह गच्छेयुः इति सर्वत्र प्रतिबन्धनानि समधिकानि। तत्सर्वं परिवर्तयितुम् इच्छति, येन अयं सौदी अरेबिया देशं पर्यटनस्थलमिव प्रचारयितुम् इच्छति, येन प्रपञ्चे विविधदेशेभ्यो पर्यटकाः अत्र आगच्छेयुः। अधुनापि आगच्छन्ति, किन्तु विशेषतः मक्का मदीना इति क्षेत्रद्वयं तयोः पर्यटनार्थमेव महम्मदीयाः विविधदेशेभ्यो आगच्छन्ति। तद्विहाय अत्र पर्यटनाय न किमपि अन्यत् स्थानं वर्तते, किन्तु तत्सर्वं परिवर्त्य पर्यटकानां सौलभ्याय यद्यदपेक्षते तत्सर्वं कर्तुं सिद्धोऽस्ति मोहम्मद् बिन् सल्मान्। एषा स्थितिरधुना यद्वर्तते अस्मिन् राष्ट्रे तत् परिवर्तयितुं प्रत्याम्नायोपायाः के इति पश्यामश्चेत् पर्यटनक्षेत्ररूपेण अस्य राष्ट्रस्य परिवर्तनम्, एवञ्च अवैधधनं राजपरिवारेण यदार्जितं पुरा तस्य स्वायत्तीकरणमपि कर्तुं सिद्धोऽस्ति। महिलाभ्यो वर्जितक्षेत्रेषु अपि धनार्जनावकाशः लभ्येरन्। तीव्रवादस्य निरोधः स्यात्। कालपरिवर्तनानुगुण्येन सङ्घसंस्करणानि भवेयुः इत्यपि चिन्तयति मोहम्मद् बिन् सल्मान्। यत् पुरा अचिन्त्यमासीत् यत् एतादृशमहम्मदीयराष्ट्रे रामायणमहाभारतादि पाठनं प्राथमिकविद्यालयेषु भवेत् इति स्थितिरासीत्, यत् तत्सर्वं परिवर्तमानं दृश्यते। मोहम्मद् बिन् सल्मान् रामायणमहाभारतादि इतिहासानां पाठनं प्राथमिकशालासु भवेत् इति विश्वसिति, एवञ्च तदर्थम् अवकाशाः कल्पयितुं सिद्धोऽस्ति अधुना। एवञ्च योगविषयेपि, योगाभ्यासविषये शरीरमानसिकवृद्ध्यर्थं योगदानं किं वर्तते इत्यपि जानात्येवम्। अत एव योगादीनाम् अभ्यासाय अपि आवश्यकाः सदुपायाः सर्वं कर्तुं सिद्धोऽस्त्ययम्। अस्य मोहम्मद् बिन् सल्मान् इत्यस्य राष्ट्राध्यक्षस्य लक्ष्यस्य अधुना अन्यपरिवारसदस्यानां सम्पत्तिविक्रयणस्य च कः सम्बन्धः? अत्र यथा पूर्वमुक्तं धनसम्पादनाय आर्थिकसमुन्नत्यै एक एव उपायः अधुना राष्ट्रस्य अस्य, तदेव तैलविक्रयणं। तद्विहाय एषा भूमिः ऊषर, तत्र न किमपि सस्यं प्ररोहति। अत एव अत्र पर्यटनस्थलम् इति छविं प्राप्येत, तदानीमेव अस्य आर्थिकी स्थितिः अग्रिमशताब्दे भवेत्। तदर्थं तत्र जलचराणां सङ्ग्रहालयः अर्थात् अक्वेरियम्स्, प्लानेटेरियम्स्, ग्रहसन्दर्शनालयाः, मृगालयाः, ज़ूस्, एवञ्च चारित्रिकदेशविशेषाणां जीर्णोद्धारणम् अर्थात् रेनोवेटिङ्ग् प्लेसस् आफ् हिस्टारिकल् इम्पार्टेन्स्, एवञ्च स्थानिककलानां प्रोत्साहनं, प्रदर्शनं, नृत्यगाननाटकादीनां प्रदर्शनम्, एतत् सर्वं भवेत्। प्रमोटिङ्ग् लोकल् आर्ट् अण्ड् एक्सिबिटिङ्ग् द आर्ट् फॉर फॉरेन टूरिस्ट। एवञ्च यातायातसौकर्याः भवेयुः। अधिकाधिकाः यात्रिकाः तदैव आगच्छन्ति यदा तेषां तद्देशविहारानुभवः सुखकरः, प्रमोदभरितः, सुरक्षितश्च स्यात्। एतदर्थं स्थानिकानां देशवासिनां सौजन्यमपेक्षते। अत एव देशेऽस्मिन् क्वचित् प्रतिबन्धनेषु शैथिल्यता, क्वचित् तेषां प्रतिबन्धनानां निरस्तीकरणं च कृत्वा
अयं देशोऽपि प्रपञ्चे अन्यदेशवत् अत्याधुनिकः अभ्युदय पथि शरवेगेण चलितुं संसिद्धः इति छविं साधयितुं प्रयतते अयं युवा राष्ट्राध्यक्षः। राजकुटुम्बस्य सम्पत्तिविक्रयणाय अन्योपि विचारः अथवा अन्यदपि कारणं वर्तते। यतोहि यदि धनं न दीयते, अस्य अधुना अनुरोधः वर्तते राजपरिवारेभ्यो इदं सर्वं साधनीयं। यदि सौदी अरेबिया पर्याटकस्थलं भवेत् तर्हि धनमपेक्षते देशनिर्माणाय। तत्सर्वं कस्मात् प्राप्यते इति विचिन्त्य अस्य अभ्यर्थना आसीत् राजसदस्याः एतदर्थं धननिवेशः कुर्युः अथवा धनं यच्छेयुः इति। यदि धनं न दीयते तर्हि तदा तादृशं धनं स्वायत्तीकर्तुं तेषां धनं स्वायत्तीकर्तुमपि अयं सिद्धो भवति इति भयेनापि एते स्व अमूल्यसम्पत्तीनां विक्रयणं कुर्वन्तः सन्ति। अस्य राष्ट्रस्य प्रगतिः तैलाधारिता कालः परिवर्तमानः अस्ति। यथा पूर्वं विश्वस्य तैले आसक्तिः न स्यात्, तादृशी स्थितिः यदा प्राप्यते तत्सम्मुखीकर्तुं सौदी सिद्धो भवेत् इति सदुद्देश्येणैव कृताः प्रयत्नाः इमे सर्वे। एवञ्च राजपरिवारसदस्येभ्यो अनेन कृताः अन्यनियमाः पश्यामश्चेत् एतस्य चित्तशुद्धिः अस्माभिः अवगन्तुं शक्यते। यथा पूर्वं राजसदस्याः राजकुटुम्बिकाः करमुक्तिं न प्राप्नुयुः, नो फ्री टैक्स। एवञ्च प्रायोजितविहारयात्राः वर्जिताः एतेभ्यो अधुना नो स्पान्सर्ड वेकेशन्स। सर्वेषां प्रासादेषु नैके सेवकाः भवन्ति, तेषां पोषणमपि राजभारे राजस्य आर्थिकस्थितिं न्यूनीकुर्यात्। अत एव तेन सदस्यस्य प्रत्येकं सदस्यस्य 4 सेवकाः स्युः। ततोपि अधिकाः यदि कश्चन सदस्यस्य भवन्ति प्रत्येकं सेवकाय $500 परिमितकरः देयो भवति इति नियमोऽपि स्थापितः। एतेन अस्य राष्ट्रस्य छविपरिवर्तनम् अवश्यं भवेत्। एवञ्च राजसदस्याः ये अवैधरूपेण धनसम्पादनं कृतवन्तः आसीत् पुरा, तेषां समेषां धनं प्रजालाभाय भवेत् इति मोहम्मद् बिन् सल्मान् इत्यस्य आशयः। अत एव आचार्येण चाणक्येन यथा उक्तम्, उपार्जितानां वित्तानां त्याग एव हि रक्षणं, तडागोदरसंस्थानां परीवाहैवाम्भसाम् इति।